of the daily ritual of the Bharata Samaja to help you with the correct pronunciation and intonation, which is essential. Harihi Om Apavitrah Pavitro Va Sarvavastham Gatopi Va Yasmaret Pundarikaksham Sabhahyabhyantara Shuchihi Om Suryascha Mamanyuscha Manyupatayascha Manyukrutebhyaha Papebhyo Rakshantam Yadratriya Papamakarsham Manasa Vacha Hastabhyam Padbhyam Udarena Shishna Ratristadavalumpatu Yatkincha Duritam Mayi Idamaham Mamamrita Yonau Surye Jyotishi Juhomi Swaha Om Agamartham tu Devanam Gamanartham tu Rakshasam Kurve Ghantāravam Tatra Devatahvana Lanchanam Apasarpantu Te Bhuta Ye Bhuta Bhumi Samsita Ye Bhuta Vignakartaras Te Gacchantu Shivajñaya Apakramantu Bhutani Pishachas Sarvato Disham Sarveshamavirodhena Brahma Karma Samarabhe Om Bhurbhuvassuvaha Om Yena Devah Pavitrena Atmanam Punate Sada Tena Sahasradharena Pavamanyah Punantuma Prajapatyam Pavitram Shatodhyamam Hiranmayam Tena Brahma Vido Vayam Putam Brahma Punimahe Indrasuniti Sahama Punatu Tomaswastya Varunas Samichya Yamo Raja Pramrinabhi Punatuma Yataveda Morjayantya Punatu Om Bhuh Om Bhuvaha Om Suvaha Om Mahaha Om Janaha Om Tapaha Om Satyam Om Tatsaviturvarenyam Bhargo Devasya Dhimahi Dhiyo Yonah Prachodayat Om Apo Jyotirasomritam Brahma Bhurbhuvassuvarom Om Bhurbhuvassuvaha Om Chatvari Shringa Trayo Asya Pada Dve Shirshe Saptahastaso Asya Tridha Baddho Vrishabho Roraviti Mahodevo Martyam Avivesha Esha hi Devah Pradisho Nusarvah Purvo hi Jatassa Ugarbhe Antaha Savijayamanas Sajanishyamanaha Pratyang Mukhastisthati Sarvato Mukha Om
ॐ अग्नये स्वाहा अग्नय इदं न मम ॐ सूर्याय स्वाहा सूर्यायेदं न मम ॐ प्रजापतये स्वाहा प्रजापतय इदं न मम ॐ अग्नेनय सुपथाराये अस्मान् विश्वानि देव वयुनानि विद्वान् युयोध्यस्मज्जुहुराणमेनो भूयिष्ठां ते नम उक्तिं विधेम मित्रस्य चर्षणी धृतश्रवो देवस्य सानसिं सत्यं चित्रश्रवस्तमं मित्रो जनान् यातयति प्रजानन् मित्रोदाधार पृथिवीमुतद्यां मित्रः कृष्टीरनिमिषाभिचष्टे सत्याय हव्यं घृतवद्विधेम प्रसमित्रमर्तो अस्तु प्रयस्वान् यस्त आदित्य शिक्षति व्रतेन न हन्यते न जीयते त्वोतो नैनमंहो अश्नोत्यन्तितो न दूरात् ॐ भूः ॐ भुवः ॐ सुवः ॐ महः ॐ जनः ॐ तपः ॐ सत्यम् ॐ तत्सवितुर्वरेण्यं भर्गो देवस्य धीमहि धियो यो नः प्रचोदयात् ओमापो ज्योतिरसोऽमृतं ब्रह्म भूर्भुवः सुवरोम् ॐ दधिक्राव्णो अकार्षं जिष्णोरश्वस्य वाजिनः सुरभिनो मुखाकरत् प्रण आयूंषितारिषत् ॐ आपोहिष्ठा मयो भुवस्तान ऊर्जे दधातन महेरणाय चक्षसे यो वः शिवतमो रसस्तस्य भाजयते हनः उशतीरिव मातरः तस्मा अरं गमाम वो यस्य क्षयाय जिन्वथ आपो जनयथाचनः ॐ आपो वा इदगं सर्वं विश्वाभूतान्यापः प्राणाव आपः पशव आपोन्नमापोऽमृतमापः सम्राडापो विराडापः स्वराडापश्छन्दांस्यापो ज्योतिंस्यापो यजुंस्यापः सत्यमापः सर्वा देवता आपो भूर्भुवः सुवराप ॐ इमं मे वरुणश्रुधी हवमद्या च मृडय त्वामवस्युराचके तत्त्वायामे ब्रह्मणा वन्दमानस्तदाशास्ते यजमानो हविर्भिः अहेडमानो वरुणेह बोध्युरुसगंस मान आयुः प्रमोषीः यच्चिद्धिते विशो यथा प्रदेव वरुणव्रतम् मिनिमसि द्यविद्यवि यत्किञ्चेदं वरुणदैव्ये जनेभिद्रोहं मनुष्याश्चरामसि
अचित्तीयत्तव धर्मायुयोऽपिम मानस्तस्मादेन सो देवरीरिषः कितवासो यद्रिरिपुर्नदिवि यद्वाघा सत्यमुत यन्न विद्म सर्वाताविश्य शिथिरेव देवाथा ते स्याम वरुणप्रियासः ॐ प्राणापान व्यानोदान समानामे शुद्ध्यतां ज्योतिरहं विरजा विपाप्मा भूयासं स्वाहा ॐ पृथिव्यप्तेजो वायुवाकाशामे शुद्ध्यतां ज्योतिरहं विरजा विपाप्मा भूयासं स्वाहा ॐ शब्दस्पर्श रूपरसगन्धामे शुद्ध्यतां ज्योतिरहं विरजा विपाप्मा भूयासं स्वाहा ॐ मनोवाक्काय कर्माणि मे शुद्ध्यतां ज्योतिरहं विरजा विपाप्मा भूयासं स्वाहा ॐ अन्नमय प्राणमय मनोमय विज्ञानमय आनन्दमया मे शुद्ध्यतां ज्योतिरहं विरजा विपाप्मा भूयासं स्वाहा ॐ आत्मा मे शुद्ध्यतां ज्योतिरहं विरजा विपाप्मा भूयासं स्वाहा ॐ अन्तरात्मा मे शुद्ध्यतां ज्योतिरहं विरजा विपाप्मा भूयासं स्वाहा ॐ परमात्मा मे शुद्ध्यतां ज्योतिरहं विरजा विपाप्मा भूयासं स्वाहा ॐ भूः ॐ भुवः ॐ सुवः ॐ महः ॐ जनः ॐ तपः ॐ सत्यम् ॐ तत्सवितुर्वरेण्यं भर्गो देवस्य धीमहि धियो यो नः प्रचोदयात् ओमापो ज्योतिरसोऽमृतं ब्रह्म भूर्भुवस्सुवरोम् ॐ आसत्येन रजसा वर्तमानो निवेशयन् अमृतं मर्त्यं च हिरण्ययेन सवितारथेना देवो याति भुवना विपश्यन् उद्वयं तमसस्परिपश्यन्तो ज्योतिरुत्तरं देवं देवत्रा सूर्यम् अगन्मज्योतिरुत्तमम् उदुत्यं जातवेदसं देवं वहन्ति केतवः दृशे विश्वाय सूर्यम् चित्रं देवानाम् उदगादनीकं चक्षुर्मित्रस्य वरुणस्याग्नेः आप्राद्यावा पृथिवी अन्तरिक्षगं सूर्य आत्मा जगतस्तस्थुषश्च ॐ आर्द्रं जलति ज्योतिरहमस्मि ज्योतिर्ज्वलति ब्रह्माहमस्मि योऽहमस्मि ब्रह्माहमस्मि अहमस्मि ब्रह्माहमस्मि अहमेवाहम्
मां जुहोमे स्वाहा ॐ भूः ॐ भुवः ॐ सुवः ॐ महः ॐ जनः ॐ तपः ॐ सत्यम् ॐ तत्सवितुर्वरेण्यं भर्गो देवस्य धीमहि धियो यो नः प्रचोदयात् ओमापो ज्योतिरसोऽमृतं ब्रह्म भूर्भुवस्सुवरोम् ॐ सहस्रशीर्षा पुरुषः सहस्राक्षः सहस्रपात् स भूमिं विश्वतो वृत्वा अत्यतिष्ठद्दशाङ्गुलं पुरुष एवेदं सर्वं यद्भूतं यच्च भव्यम् उतामृतत्वस्येशानः यदन्नेनातिरोहति एतावानस्य महिमा अतो ज्यायांश्च पूरुषः पादोऽस्य विश्वाभूतानि त्रिपादस्यामृतं दिवि ॐ तद्विष्णोः परमं पदं सदा पश्यन्ति सूरयः दिवीव चक्षुराततं तद्विप्रासो विपन्यवो जागृवांसमिल्धते विष्णोर्यत् परमं पदम् ॐ नमस्ते अस्तु भगवन् विश्वेश्वराय महादेवाय त्र्यम्बकाय त्रिपुरान्तकाय त्रिकाग्निकालाय कालाग्निरुद्राय नीलकण्ठाय मृत्युञ्जयाय सर्वेश्वराय सदाशिवाय श्रीमन्महादेवाय नमः ॐ सहस्रशीर्षं देवं विश्वाक्षं विश्वशम्भुवं विश्वं नारायणं देवम् अक्षरं परमं पदं विश्वतः परमं नित्यं विश्वं नारायणं हरिं विश्वमेवेदं पुरुषस्तद्विश्वमुपजीवति पतिं विश्वस्यात्मेश्वरयं शाश्वतं शिवमच्युतं नारायणं महाज्ञेयं विश्वात्मानं परायणं नारायणः परं ब्रह्म तत्त्वं नारायणः परः नारायणः परो ज्योतिरात्मा नारायणः परः नारायणः परो ध्याता ध्यानं नारायणः परः यच किञ्चिज्जगत्सर्वं दृश्यते श्रूयतेऽपि वा अन्तर्बहिश्च तत्सर्वं व्याप्य नारायणस्थितः अनन्तमव्ययं कविं समुद्रेऽन्तं विश्वशम्भुवम् स ब्रह्मा स शिव स हरिः सेन्द्रः परमस्वराट् ॐ तद्ब्रह्म ॐ तद्वायुः ॐ तदात्मा ॐ तत्सत्यम् ॐ तत्सर्वम् ॐ तत्पुरोर्नमः अन्तश्चरति भूतेषु गुहायां विश्वमूर्तिषु त्वं यज्ञस्त्वं वषट्कारस्त्वं
सोमस्त्वम् इन्द्रस्त्वम् रुद्रस्त्वम् विष्णुस्त्वम् ब्रह्मा त्वम् प्रजापतिः त्वम् तदाप आपो ज्योतिरसोऽमृतम् ब्रह्म भूर्भुवस्सुवरोम् ॐ ऋतगम् सत्यम् परम् ब्रह्म पुरुषम् कृष्णपिङ्गलम् ऊर्ध्वरेतम् विरूपाक्षम् विश्वरूपाय वै नमः ॐ भूर्भुवस्सुवः ॐ तत्सवितुर्वरेण्यम् भर्गो देवस्य धीमहि धियो यो नः प्रचोदयात् देवसवितः प्रसुव सत्यम् त्वर्तेन परिषिञ्चामि ॐ प्राणाय स्वाहा ॐ अपानाय स्वाहा ॐ व्यानाय स्वाहा ॐ उदानाय स्वाहा ॐ समानाय स्वाहा ॐ ब्रह्मणे स्वाहा ॐ ब्रह्मणिम आत्मामृतत्वाय भूर्भुवस्सुवरोम् ॐ हृद्यास्म हव्यैर्नमसोपसद्य मित्रम् देवम् मित्रधेयम् नो अस्तु अनुराधान् हविषा वर्धयन्तः शतं जीवेम शरदस्य वीराः ॐ तच्छं योरावृणीमहे गातुं यज्ञाय गातुं यज्ञपतये दैवी स्वस्तिरस्तु नः स्वस्तिर्मानुषेभ्यः ऊर्ध्वं जिगातु भेषजम् शन्नो अस्तु द्विपदे शं चतुष्पदे ॐ शान्ति शान्ति शान्तिः ॐ सर्वे वै सुखिनः सन्तु सर्वे सन्तु निरामयाः सर्वे भद्राणि पश्यन्तु न कश्चित् दुःखभाग् भवेत् ॐ शान्ति शान्ति शान्तिः ॐ तत्सद्ब्रह्मार्पणमस्तु।